सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन महात्मा कञ्चित् ग्रामम् आगतवान्। प्रतिदिनं तस्य प्रवचनं प्रचलति स्म। तत् श्रोतुं बहवः उपस्थिताः भवन्ति स्म। एकस्मिन् दिने प्रवचनस्य अन्ते कश्चित् अपृच्छत्, महात्मन्, जीवने बह्व्यः समस्याः, तासां कारणतः निश्चिन्तता न प्राप्यते। सर्वाः समस्याः निवार्य तृप्त्या जीवनं यापनीयम् इति मम इच्छा। तदर्थं मया किं करणीयम् इति। तत् श्रुत्वा महात्मा सकृत् मन्दहासं प्रदर्श्य अवदत्, आदौ भवान् कांश्चन सजीवान् मण्डूकान् आनयतु। तदनन्तरम् अहं भवतः समस्यायाः परिहारोपायं वदिष्यामि इति। महात्मनः आदेशः कथं निराकर्तुं शक्येत? अतः सः प्रश्नकर्ता अन्यैः सह कासारं गत्वा महता प्रयत्नेन कांश्चन मण्डूकान् आनीतवान्। महात्मा काञ्चित् तुलाम् अपि आनायितवान्। ततः सः प्रश्नकर्तारम् उद्दिश्य, एतेषां मण्डूकानां भारं ज्ञात्वा वद तावत् इति उक्त्वा ततः निर्गतवान्। सः प्रश्नकर्ता अन्येषां साहाय्येन मण्डूकानां तोलनाय उद्यतः अभवत्। अल्पे एव काले तेन अवगतं मण्डूकानां तोलनं कियते क्लेशाय इति। यावत् एकः घटे स्थाप्यते तावता अपरः उत्प्लवते स्म। अतः घटे सर्वेषां मण्डूकानां स्थापनं कर्तुं न शक्तम् एव। तथापि प्रयत्नः तु तेन क्रियमाणः आसीत् एव। किञ्चिदनन्तरं तत्र प्रत्यागतः महात्मा अवदत्, अलं एतेन प्रयासेन यथा मण्डूकाः एकत्र स्थापयितुं न शक्याः, तथैव समस्यानां सर्वासां निवारणम् अपि न शक्यम्। एकस्याः परिहारः यावत् चिन्त्येत तावता अपरा उपस्थिता भवेत्। कदाचित् तु अधिकाः समस्याः युगपत् उपस्थिताः भवेयुः। अतः समस्यानां मध्ये एव जीवनीयम् अस्माभिः। तदर्थं मार्गः कः? प्रश्नकर्ता अपृच्छत्। उद्यमः, साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः इत्येते 6 गुणाः आश्रयणीयाः। एते गुणाः यदि अस्मासु स्युः तर्हि सर्वान् क्लेशान् निवार्य अग्रे गन्तुं शक्नुयाम वयम् इति बोधितवान् महात्मा।